वीरः हनूमान् शतकण्ठस्य संहारः। रामस्य राज्यपालनसमये उत्तरदिशि गन्धर्वाः प्रजाः पीडयितुम् आरब्धवन्तः। तदा भरतः ससैन्यं तत्र गत्वा घोरं युद्धं कृत्वा तान् गन्धर्वान् पराजितवान्। तेषां पीडातः विमुक्ताः प्रजाः सुखेन आसन्। अनन्तरं वायव्यादिशि लवणासुरनामकः राक्षसः जनान् पीडयितुम् आरब्धवान्। तदा शत्रुघ्नः रामस्य आदेशानुसारं दिव्यास्त्राणि स्वीकृत्य लवणासुरेण सह युद्धार्थं सन्नद्धः। राक्षसस्य मायामन्त्रादिकं सम्मुखीकर्तुं विभीषणः अपि शत्रुघ्नेन सह युद्धार्थं गच्छति चेत् वरम् इति विचिन्त्य रामः लङ्कां प्रति वार्तां प्रेषितवान्। विभीषण, भवता अनुक्षणम् आगन्तव्यम् इति। द्वित्रेषु एव दिनेषु विभीषणः राक्षसवीरैः सह अयोध्याम् आगतवान्। स विभीषणः शत्रुघ्नः राक्षसवीरैः सह लवणासुरस्य संहारार्थं प्रस्थितः। शत्रुघ्न लवणासुरयोः मध्ये घोरं युद्धं प्रवृत्तम्। शत्रुघ्नः स्वसामर्थ्येन लवणासुरस्य सैन्यं नाशितवान्। विभीषणादयः राक्षसवीराः अपि महता पराक्रमेण युद्धं कृतवन्तः। शत्रुघ्नः लवणासुरं मारितवान्। विजयिनौ शत्रुघ्नः विभीषणः च सैन्येन सह अयोध्यां प्रत्यागतवन्तौ। कदाचित् श्रीरामः सभामण्डपे सिंहासने उपविष्टवान् आसीत्। रामस्य वामभागे सीता अपि उपविष्टवती आसीत्। पुरतः हनूमान्, भरतः, लक्ष्मणः, शत्रुघ्नः, सुग्रीवः, अङ्गदः, नलः, नीलः, जाम्बवान्, विभीषणः, वसिष्ठः, वामदेवादयः च उपविष्टवन्तः आसन्। तस्मिन् समये महामुनिः अगस्त्यः तत्र आगतवान्। आगतं मुनिं रामः नमस्कृत्य सत्कृत्य च कुशलादिकं पृष्टवान्। तदा अगस्त्यः उक्तवान्, दुष्टशिक्षणं शिष्टरक्षणं च कुर्वन् अस्ति भवान्। एवं सति अस्माकं किं कष्टम्? लोककण्टकं रावणं संहृत्य महतीं कीर्तिं सम्पादितवान् अस्ति भवान्। किन्तु इतोपि एकं जगत्कण्टकम् अस्ति। तप्तसमुद्रस्य अपरभागे विद्यमाने मायानगरे शतकण्ठनामकः राक्षसः चिन्तयन् अस्ति यत् भवान् जेतव्यः इति। भवता तस्य संहारः करणीयः इति। अगस्त्यस्य वचनं श्रुत्वा रामः आश्चर्येण उक्तवान्, मुनिवर्य, शतकण्ठः कः? तस्य विषये कृपया किञ्चित् विस्तरेण वदतु इति। तदा अगस्त्यः उक्तवान्, कश्यपस्य पत्नी वसुमती नामिका आसीत्। सूर्यास्तसमये गर्भं धृतवती इति कारणतः सा विकृताकारं किञ्चित् प्रसूतवती। तस्याः पुत्रः एव शतकण्ठः। शतकण्ठः ब्रह्माणम् उद्दिश्य कठोरं तपः कृतवान्। तस्य तपसा सन्तुष्टः ब्रह्मा उत्तमैः शक्तियुतैः वरैः शतकण्ठम् अनुगृहीतवान्। ब्रह्मणः वरेण प्रभावितः शतकण्ठः त्रयः लोका अपि मया जेतव्या इति चिन्तयन् अस्ति। भवता सह शतकण्ठः मारणीयः इति। रामः किञ्चिदिव चिन्तयन् अगस्त्यं पृष्टवान्, शतकण्ठस्य स्वरूपं कीदृशम्? तस्य सैन्यबलं कियत्? तस्य सामर्थ्यं कियत् इति। तदा अगस्त्यः, शतकण्ठः रावणस्य अपेक्षया 10 गुणितं प्रतापवान्। तस्य कण्ठध्वनिः भीकरः। अतः एव शतकण्ठः इति तस्य नाम प्रसिद्धं जातम्। भवता कर्तुम् असाध्यम् इति किमपि नास्ति। तस्य संहारः कथम् इति भवान् एव चिन्तयतु इति उक्त्वा ततः गतवान्। अगस्त्यस्य गमनानन्तरं रामः अनुजान् उद्दिश्य,
युद्धे रावण कुम्भकर्णादीन् राक्षसान् मारयित्वा श्रान्तः अस्मि अहम्। लक्ष्मणोऽपि मम साहाय्यं कुर्वन् श्रान्तः। भरतः गन्धर्वैः सह युद्धकरणेन श्रान्तः। शत्रुघ्नस्तु लवणासुरेण सह युद्धं कृत्वा श्रान्तः। इदानीं शतकण्ठस्य मारणार्थं कं नियोजयाम? शतयोजनदूरस्य समुद्रस्य अतिक्रमणम् अपि कष्टकरम् एव इति वदन् चिन्तामग्नः जातः। अकस्मात् रामस्य दृष्टिः पुरतः उपविष्टे हनूमति केन्द्रीकृता। अनुक्षणं रामः हनूमन्तम् उक्तवान्, हे आञ्जनेय, भवता एव एतत् कार्यं साधयितुं शक्यम्, यतः भवान् एकपादरुद्रः इति। तदा हनूमान्, प्रभो, भवतः पराक्रमस्य पुरतः राक्षसानां सामर्थ्यम् अतीव अल्पम्, अतः अलं चिन्तया मम पृष्ठस्य उपरि स्थित्वा तान् राक्षसान् मारयतु भवान् इति उक्तवान्। तदा रामः हनूमन्तम् आलिङ्ग्य, भवतः पराक्रमः यावत् अस्ति तावत् अन्यस्य कस्यापि नास्ति इति वदन् हनूमतः प्रशंसां कृतवान्। रामस्य पार्श्वे उपविष्टा सीता एतत् सर्वं शृण्वती आसीत्। सा रामं पृष्टवती, हनूमान् एकपादरुद्रः इति उक्तं भवता। रुद्रांशयुक्तः चेत् एषः किमर्थं कपिरूपं धृतवान् इति। तदा रामः उक्तवान्, पूर्वम् एकपादरुद्रः ब्रह्माण्डं पालयन् आसीत्। महारुद्रगणाः तस्य सेवां कुर्वन्ति स्म। रुद्रः कदाचित् स्वध्यानशक्त्या महाविष्णोः रूपं दृष्टवान्। आत्मनः रक्षणं यः करोति तस्य ईश्वरस्य एव एतत् रूपं स्यात् इति चिन्तितवान् रुद्रः। अनन्तरः सः रुद्रः विश्वस्य पर्यटनं कृत्वा भूलोकं प्रत्यागतवान्। ईश्वरे लीनः जातः च। तस्य ईश्वरस्य अंशतः एषः हनूमान् जन्म प्राप्तवान् इति। अनन्तरं रामः शतकण्ठस्य संहारार्थं युद्धार्थं गन्तुं सन्नद्धः। सीता अपि रामेण सह युद्धार्थं गन्तुम् इच्छां प्रकटीकृतवती। लक्ष्मणः, भरतः, शत्रुघ्नः, सुग्रीवः, विभीषणादयः अन्ये वीराधिवीरादयः चापि रामेण सह प्रस्थिताः। हनुमान् भूमिः आकाशः सर्वाः दिशः च यथा पूर्णाः स्युः तथा विश्वरूपं धृतवान्। भयजनकम् आश्चर्यजनकं च तस्य रूपं दृष्ट्वा सर्वे चकिताः। अनन्तरं हनूमान् अवनम्य स्थितवान्। तस्य पृष्ठस्य उपरि रामः सीतया सह आरूढवान्। रामम् अनुसृत्य राक्षससमूहः वानराः च आरूढवन्तः। अनन्तरं हनूमान् आकाशे उड्डयनं कृतवान्। सर्वे अपि हनूमतः उपरि उपविश्य गगनप्रयाणं कृतवन्तः। आकाशे गच्छन् हनूमान् मेरुपर्वतः इव दृश्यते स्म। मार्गे गमनसमये रामः सीतायै समुद्रान् दर्शयति स्म। बहुदूरप्रयाणानन्तरं मायानगरं दृष्टम्। तत्र शतकण्ठस्य भवनं परितः सुवर्णस्य प्राकारः आसीत्। मायानगरस्य लङ्कायां नन्दनवनम् आसीत्। रामः हनूमन्तम् उक्तवान्, अत्रैव तिष्ठतु इति। हनूमान् तत्रैव स्थितवान्। सैन्यम् अवतीर्णम्। रामः सुग्रीवादीन् आज्ञापितवान् यत् राक्षसैः सह युद्धार्थं गच्छन्तु इति। अनुक्षणं सुग्रीवः, अङ्गदः, विभीषणः इत्यादयः महावीराः सैन्येन सह शतकण्ठं प्रति युद्धार्थं प्रस्थिताः। वानरसैन्यं राक्षससैन्यं च दुर्गं परितः विद्यमानां परिखां शिलापातनादिभिः भूमिसमां कृत्वा दुर्गस्य भित्तिः रक्षागोपुराणि च पातितवन्तः। द्वारबन्धान् अपि पातितवन्तः। वानराणां राक्षसानां च प्रभावं दृष्ट्वा चकिताः शतकण्ठस्य दुर्गरक्षकाः कालकेयादयः
एतस्य नगरस्य पालकः शतकण्ठः इति एते वानराः न जानन्ति। प्राणरक्षणम् अपि कष्टाय भवति इति यदि एते जानीयुः तर्हि निश्चयेन पलायनं कुर्युः इति चिन्तयन्तः उच्चैः सिंहगर्जनं कृतवन्तः। अनन्तरं कालकेयादयः विविधैः आयुधैः वानरसैन्यस्य उपरि आक्रमणं कृतवन्तः। तेषाम् आक्रमणं सोढुम् अशक्तं वानरसैन्यम् इतस्ततः विकीर्णं जातम्। तदा विभीषणः राक्षससैन्यम् अग्रे युद्धार्थं प्रेषितवान्। राक्षसाः वानराः च मिलित्वा कालकेयादीन् शतकण्ठपक्षीयान् सम्मुखी कृतवन्तः। घोरं युद्धं प्रवृत्तम्। तस्मिन् समये शिवपूजायां मग्नः शतकण्ठः युद्धस्य कोलाहलं श्रुत्वा द्वारपालकं स्वसमीपम् आहूय पृष्टवान्, कः कोलाहलः इति। द्वारपालकः शतकण्ठं नमस्कृत्य, स्वामिन्, कश्चित् राजा वानरस्य उपरि आरुह्य वानर राक्षससैन्येन सह कुतश्चित् आगतवान् अस्ति। कालकेयादयः तैः सह युद्धं कुर्वन्तः सन्ति। सः एव कोलाहलः इति। देवताः एव मां प्रणमन्ति। एवं स्थिते कश्चित् राजा वानरसैन्येन सह युद्धार्थम् आगतः अस्ति इत्येतत् हास्यास्पदम् इति वदन् शतकण्ठः मन्त्रिणः अन्यान् सैनिकान् च आहूय उक्तवान्, युद्धार्थं सन्नद्धाः भवन्तु इति। ततः सः शिवपूजां मध्ये एव परित्यज्य स्वयं युद्धार्थं प्रस्थितः। युद्धार्थम् आगतस्य शतकण्ठस्य किरीटस्य अपूर्वां कान्तिं, तस्य गर्वोन्मादं च पश्यन् रामः चकितः। तदा रामस्य अन्तरङ्गं जानन् हनूमान्, स्वामिन्, भवान् शतकण्ठस्य दर्शनेन चकितः मौनं स्थितवान्। भवतः पराक्रमस्य एकः अंशः अपि एतस्मिन् राक्षसे नास्ति इति वदन् महता वेगेन शतकण्ठं वक्षस्थले प्रहृतवान्। हनूमतः ताडनेन अधः पतितः शतकण्ठः अनुक्षणम् उत्थाय परितः स्थितं हनूमन्तं दृष्ट्वा, रे वानर, कियान् बलवान् अस्ति भवान्, यस्य दर्शनात् एव त्रयः अपि लोकाः भीताः भवन्ति, तादृशम् अपि मां मुष्टित्ताडनेन पातितवान् भवान्। बहुत्र अटित्वा अनेकान् देवान् जित्वा एतादृशं स्थानं प्राप्तवान् अस्मि अहम्। किन्तु मां ताडयितुं कस्यापि धैर्यं न आसीत्। इदानीं मया दीयमानं शूलस्य ताडनं पश्यतु इति वदन् शूलं हनूमतः उपरि क्षिप्तवान्। अपरक्षणे एव हनूमान् तत् शूलं भञ्जितवान्। साधु साधु इति वदन् शतकण्ठः पुनः मुद्गरखड्गादीनि हनूमति प्रयुक्तवान्। किन्तु हनूमान् शतकण्ठस्य आयुधानि सर्वाणि भञ्जितवान्। हनूमतः साहसं दृष्ट्वा सन्तुष्टः रामः धनुः स्वीकृत्य युद्धार्थं सन्नद्धः। विभीषणः अपि रामस्य साहाय्यार्थम् आगतवान्। शतकण्ठेन सह युद्धम् आरब्धवन्तौ रामः विभीषणः च। रामविभीषणाभ्यां विमुच्यमानान् घोरातिघोरान् अपि बाणान् शतकण्ठः मध्ये मार्गम् एव भञ्जयन् तौ द्वौ अपि लङ्कायां पातितवान्। तदा हनूमान् स्वपुच्छेन सेतुं निर्मितवान्। सेतुद्वारा रामविभीषणौ उपरि आगतवन्तौ पुनः शतकण्ठेन सह युद्धम् आरब्धवन्तौ। तस्मिन् समये वानराः अपि शिलखण्डान् वृक्षान् च शतकण्ठं लक्ष्यीकृत्य क्षिप्तवन्तः। शतकण्ठः सर्वम् अपि स्वकीयेन अस्त्रप्रभावेण नाशितवान्। शतकण्ठस्य आक्रमणं सोढुम् अशक्ताः अङ्गदः, नलः इत्यादयः महावीराः पलायितवन्तः। रामस्य त्रयः अनुजाः अपि पलायितवन्तः। तदा ससीतः रामः हनूमतः उपरि उपविश्य
युद्धार्थम् आगतवान्। तदा शतकण्ठः रामम् उपहासमिश्रितेन स्वरेण पृष्टवान्, मया सह युद्धं नाम रावणेन सह यथा युद्धं कृतं तथा इति चिन्तितवान् वा भवान्? वानरस्य उपरि उपविश्य किमर्थम् एतावत् दूरम् आगतवान् भवान्? सीताम् अपि किमर्थम् आनीतवान् इति। रामः शतकण्ठं प्रति किमपि उत्तरं न दत्तवान्, अपि तु तं लक्ष्यीकृत्य अस्त्राणि प्रयुक्तवान्। तदा रामस्य पुरतः कोटिसङ्ख्याकाः शतकण्ठाः सन्ति वा इति भासते स्म। रामेण प्रयुक्तानि सर्वाणि अपि अस्त्राणि व्यर्थानि जातानि। एतत् सर्वं दृष्ट्वा हनुमान् अतीव कुपितः। सः प्रचण्डशक्त्या शतकण्ठस्य राक्षससमूहं नाशितवान्। युद्धं कृत्वा श्रान्तः रामः विश्रान्तिम् इच्छन् स्वधनुर्बाणादिकं च सीतायै दत्तवान्। तत् स्वीकृत्य सीता शतकण्ठेन सह युद्धम् आरब्धवती। काचित् महिला युद्धं कुर्वती अस्ति इति ज्ञात्वा आश्चर्यचकितः अतीव कुपितः च शतकण्ठः महत्सामर्थ्यं दर्शितवान्। तदा सीता, रामः यदि सत्यवान् स्यात्, अहं यदि पतिव्रता स्याम्, तर्हि एतेन बाणेन एषः शतकण्ठः मरणं प्राप्नोतु इति देवं प्रार्थयन्ती बाणं प्रयुक्तवती। तेन बाणेन शतकण्ठः मृतः। तदा सीता धनुर्बाणादिकं रामाय दत्त्वा करौ योजयित्वा विनयेन तं नमस्कृतवती। सीतायाः कार्येण सन्तुष्टः रामः स्वकीयं रत्नहारं सीतायै दत्तवान्। तदा सीता रामम् उक्तवती, हनुमान् शतकण्ठस्य राक्षससैन्यं नाशयित्वा शतकण्ठस्य मारणे बहुधा साहाय्यं कृतवान् अस्ति। अतः तस्मै एव ददातु एतं हारम् इति। अनन्तरं रामः हनुमते तं मणिहारं दत्तवान्। तेन अतीव सन्तुष्टः हनुमान् मणिहारं स्वकण्ठे धरन् उक्तवान्, सीतारामाभ्याम् अनुगृहीतः एषः मणिहारः मम वक्षस्थले एव सर्वदा प्रकाशमानः तिष्ठति, मम हृदये सीतारामौ चिरं स्थापयति च इति। अनन्तरं सर्वे अयोध्यां प्रति प्रस्थिताः। विभीषणः रामस्य अनुज्ञां प्राप्य राक्षसगणैः सह लङ्कां गतवान्। सुग्रीवादयः वानराः किष्किन्धां प्रति प्रस्थितवन्तः। हनुमान् रामसमीपे एव स्थितवान्। शतकण्ठस्य संहारानन्तरं रामः नान्येन क्रमेण राज्यभारं निरूढवान्। रामराज्ये शोकः, क्रोधः, लोभः, द्वेषः इत्यादयः सर्वथा लुप्ताः जाताः। रामस्य सेवां कुर्वन् हनुमान् अयोध्यायां कालं यापयन् आसीत्। केषाञ्चन दिनानाम् अनन्तरं हनुमान् स्वमातरम् अञ्जनीदेवीं द्रष्टुम् इष्टवान्। सः रामस्य समीपं गत्वा स्वस्य इच्छां प्रकटितवान्। रामः सन्तोषेण अनुज्ञां दत्तवान्। रामस्य अनुमतिं प्राप्य गन्धमादनपर्वतसमीपे विद्यमानम् अञ्जनादेव्याः आश्रमं प्रति प्रस्थितवान् च अनुवर्तते।